하나님. 아리바나 아리아리바나 아리아리바나 아리바나 아리아리바나 아리아리바나 나나나보다가라 디세비담 카비타타얌부 파라차루 박샤람 마수타수강비라샤카라캄 나마미 비그레스와라 파다팡카잠 가니나라야나루트레 암비카야 바스카리타타 भिन्नं भिन्नं न कर्तव्यं पच्च देवा नमस्तुते निराद्रिनाथं जगतमधीशं सीदस्वरं सरणेकनाथं श्रीनीलङ्गत्राधिपति वरेण्यं सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यं जगतानन्दकन्दाय प्रणतार्तिहराय च नीलाञ्चलनिवासाय जगन्नाथाय ते नमः अनाथस्य जगन्नाथ नाथ तस्य विना संशयः नाथ तस्य दुःखं कथो प्रवहः जत्वारा द्रौपदीत्राणे जत्वारा गजमुख्यणे मायार्ते करुणामूर्ति सत्वारा गोगतवकी नन्दनाय च नन्दं गोपकुमाराय गोविन्दाय नमो नमः नारायणावतारं संसारसारं भुजगेन्द्रहारं सदावसन्तं हृदय अरविन्दे भवं भवानी सहितं नमामि सर्वमङ्गले वसु हरि बोल हरि हरि बोल हरि हरि बोल दिगंबरं दयामूर्ति दत्तात्रेयं नमस्तुते औषधे चिन्तयते विष्णु भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धें चक्रधरं ते तनुत्यागे श्रीधरं क्रियासङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नरसिंहश्च पावकजलमपर्वते रघुनन्दनं गमने वामनं च माधवं नमामि नारायणं पादपङ्कजं करोमि नारायणं पूजनं सदा वदामि नारायणं नामनिर्मलं स्मरामि नारायणं तत्त्वमेवयं नारायणं परादेवं नारायणं पराक्षरं नारायणं परागतिङ्गनं कृष्णं केशवं कञ्जारे हरे वैकुण्ठे शैव दृढभक्तिज केशवे ब्रह्मं विद्याप्रबोधश्च तस्मै नित्यं पथे नरः कर्ता हरे कर्ता